श्री गुरुचरणारविन्दाभ्यां नमो नमः। श्रीरामचन्द्रपरब्रह्मणे नमो नमः। अस्माकम् अन्यथा सिद्धिः विवरणम् अन्यथा सिद्धिः विवरणं सम्पूर्णमासीत्। अन्यथा सिद्धिविषये सारांशरूपेण यावत् मया अवगतं तावदिह वक्तुमिच्छामि। ये दोषाः सन्ति चेत् मां बोधयन्तु इति सर्वान् प्रार्थये। येन सह पूर्वभावः कारणम् आदाय वा यस्य अन्यं प्रति पूर्वभावे ज्ञाते यत् पूर्वभाव विज्ञानं जनकं प्रति पूर्ववृत्तिताम् अपरिज्ञाय न यस्य गृह्यते अतिरिक्तम् अथापि यद् भवेत् नेतावश्यक पूर्वभाविनः इति कारितम्। प्रथमम् अन्यथा सिद्धिः किमिति उक्तं येन सह पूर्वभावः। द्वितीयं किमुक्तं कारणम् आदाय वा यस्य। तृतीयम् उक्तम् अन्यं प्रति पूर्वभावे ज्ञाते यत् पूर्वभावविज्ञानं। तृतीयं किमुक्तं जनकं प्रति पूर्ववृत्तिताम् अपरिज्ञाय न यस्य गृह्यते इति। चतुर्थं पञ्चमम् उक्तम् अतिरिक्तम् अथापि यद्भवेत् नेत आवश्यकपूर्वभावः। प्रथमं येन सह पूर्वभावः, द्वितीयं कारणम् आदाय वा यस्य, तृतीयम् अन्यं प्रति पूर्वभावे ज्ञाते यत् पूर्वभावविज्ञानं। चतुर्थं भवति जनकं प्रति पूर्ववृत्तिताम् अपरिज्ञाय न यस्य गृह्यते। पञ्चमं भवति अतिरिक्तम् अथापि यद्भवेत् नेत आवश्यकपूर्वभावः। पंच अन्यथा सिद्धि पंचविधा अन्यथा सिद्धि पंचविधा। अत्र तेषाम् उदाहरणमपि कार्त्यायम् एवं दत्तम्। एते पञ्चान्यथा सिद्धा दण्डत्वादिकम् आदिमं घटादौ दण्डरूपादि द्वितीयम् अपि दर्शितं। तृतीयं तु भवेद्योम कुलालजनकोपरः। पञ्चमो रासभागः स्यात् एतेषु आवश्यकस्त्वसौ इति। एते पञ्च अन्यथा सिद्धाः यदा उक्तं पूर्वं तदा उदाहरणम् आदिमं दण्डत्वादिकम् आदिमं दण्डत्वरूपेण पञ्चप्रथमा अन्यथा सिद्धिः इति उदाहरणरूपेण दत्तं। घटादौ दण्डरूपादि द्वितीयम् अपि दर्शितं। घटादौ दण्डरूपस्य द्वितीय अन्यथा सिद्धिः कथमिति दर्शितं भवति। तृतीयं तु भवेत् व्योम। तृतीय अन्यथा सिद्धौ व्योमस्य कारणं तत्र तत् अन्यथा सिद्धित्वं कथमिति उच्यते। कुलालजनकः अपरः। चतुर्थान्यथा सिद्धौ कुलालजनकस्य तत्र अन्यथा सिद्धित्वं वर्तते वा न वा इति व्याख्यायते। पञ्चमः रासभादिः स्यात्। पञ्चम अन्यथा सिद्धौ रासवस्य विषयम् अत्र आनीतं, किन्तु तेषु आवश्यकस्त्वसौ आवश्यकं वा पञ्चमः एवम् आवश्यकं वा रासविषये किमर्थम् आवश्यकम् इति तत्र व्याख्याते। एवं तारिकायाः अर्थः वर्तते। येन सह पूर्वभावः इति प्रथमम् उक्तं खलु। तत्र पदेन सह पूर्वभावः इत्युक्ते यत् कार्यं प्रति कारणस्य पूर्ववृत्तिता येन रूपेण गृह्यते तत् कार्यं प्रति तद्रूपं यत् कार्यं प्रति घटकार्यं स्वीकुर्मः। घटकार्यं प्रति कारणस्य कारणं दण्डं दण्डस्य पूर्ववृत्तिता कारणतापि वर्तते, पूर्ववृत्तित्वमपि तत्र वर्तते। येन रूपेण गृह्यते। येन रूपेण इत्युक्ते येन धर्मेण कारणतावच्छेदकधर्मेण दण्डस्य कारणतावच्छेदकधर्मं किं स्यात् दण्डत्वं गृह्यते। तत् दण्डत्वं तत् कार्यं प्रति घटकार्यं प्रति अन्यथा सिद्धम् इति प्रथमम् अन्यथा सिद्धे व्याख्याति। यदा घटकार्ये दण्डः कारणतावच्छेदकं दण्डत्वं यदि भवति दण्डः एव कारणतारूपेण स्वीक्रियते दण्डत्वं तत्र अन्यथा सिद्धम् इति उक्तम्। द्वितीयं कारणम् आदाय वा यस्य इति। यस्य स्वातन्त्र्येण अन्वयव्यतिरेको न स्तः किन्तु कारणम् आदाय एव अन्वयव्यतिरेकः गृह्यते तत् अन्यथा सिद्धम्। यदा दण्डरूपं यदि घटकार्यम् अस्ति घटकार्ये घटरूपं वदामः वयं घटरूपम् अस्ति। घटरूपम् इत्युक्ते किम् उक्तं कारणम् आदाय एव दण्डरूपे घटरूपे कार्यनिहितपूर्ववृत्ति इति वयं वदामः। तत्र अन्यथा सिद्धं कथं भवति इत्युक्ते दण्डरूपं यदि कारणं स्वीकुर्मः स्वातन्त्र्येण दण्डरूपं भवति वा। यदि दण्डः न स्यात् चेत् दण्डरूपं भवितुम् अर्हति वा। दण्डसत्त्वे दण्डरूपं दण्डाभावे दण्डरूपाभावः वर्तते खलु।
अतः दण्डं कारणम् आदाय कारणरूपेण दण्डम् आदाय एव प्रथमं दण्डरूपेण कारणं दण्डरूपेण आदाय एव दण्डम् आदाय एव दण्डस्य रूपं वर्तते। अतः तत् अन्यथा सिद्धं स्वातन्त्र्येण तस्य अन्वयव्यतिरेको न स्तः इत्युक्तम्। दण्डं स्वीकृत्य एव दण्डरूपस्य अन्वयत्वं वा व्यतिरेकत्वं वा सिद्ध्यति, अन्यथा न सिद्ध्यति। अतः स्वातन्त्र्येण यस्य अन्वयव्यतिरेकौ न स्तः दण्डम् आदाय एव, किन्तु कारणम् आदाय एव अन्वयव्यतिरेकौ गृह्यते, तत् अन्यथा सिद्धम्। अतः अत्र अन्यथा सिद्धं किं भवति, दण्डरूपं भवति एवं। तदा किन्तु अत्र किञ्चित् विलक्षणरूपेणापि किञ्चित् वर्तते, यत्र रूपं यदा अन्यथा सिद्धं तदा धर्मी अपि कदाचित् अन्यथा सिद्धः भवति। यदा तन्तुद्वयसंयोगे पश्यामः एवं, तन्तुद्वयसंयोगे नास्ति तन्तुनाशः भवति वा इति चेत् न भवति। तन्तोः संयोगः अस्ति, किन्तु तन्तुनाशे तन्तुसंयोगे तन्तुः वर्तते एव, तन्तुसंयोगनाशे तन्तुः तदापि वर्तते खलु, व्यतिरेकः तत्र सम्भवति वा इति चिन्तयामः चेत् न सम्भवति। अतः यत्र तन्तुरूपे तन्तुद्वयसंयोगस्यापि कारणता भवत्येव, अतः स्वतन्त्र अन्वय व्यतिरेक शून्यत्वम् इति धर्मम् अत्र आवश्यकं भवति। प्रकृतकार्यनीत पूर्ववृत्तित्व प्रकारक गृहीय कारणतावच्छिन्न विशेष्याश्रयत्वं तन्तुरूपे वर्तते। अतः एव तत्र उक्तमस्ति स्वतन्त्र अन्वय व्यतिरेक शून्यत्वम् इति भावम् अत्र आवश्यकम् इति उक्तमस्ति। तृतीया अन्यथा सिद्धिः अन्यं प्रति पूर्वभावे ज्ञाते यत् पूर्वभाव विज्ञानम्। तृतीयं तु भवेत् व्योम इति उक्तं खलु। अन्यं प्रति पूर्ववृत्तित्वं गृहीत्वा एव, अन्यं प्रति इत्युक्ते शब्दं प्रति पूर्ववृत्तित्वं, शब्दं प्रति पूर्ववृत्तित्वं किं भवति, आकाशः इति स्वीकुर्मः, घटनेतः पूर्ववृत्ति आकाशम् इति कारणतः वयं वदामः। अन्यं प्रति शब्दं प्रति घटनेतः पूर्ववृत्ति तावच्छेदकम् आकाशत्वं तत्र, यदि आकाशं वयं स्वीकुर्मः, आकाशं किमर्थं स्वीकरणीयम् इत्युक्ते कारणतावच्छेदकेन तत्र शब्द घटः इति शब्दः वर्तते खलु, घटः तत् शब्दं तु आकाशे वर्तते। यदि आकाशः विभुपदार्थः कालत्रयेपि वर्तते, अतः घटनिर्माणे घटस्य पूर्ववृत्तित्वम् आकाशस्य सर्वदा स्यादेव। अतः शब्दं प्रति आकाशस्य, शब्दं प्रति किं भवति तत्र आकाशत्वं, यदि घटकार्ये आकाशं वयं कारणत्वेन स्वीकुर्मः, तत्र कारणतावच्छेदकं किं भवति, आकाशत्वं भवति। आकाशत्वं नाम शब्दसमवायि कारणत्वं भवति। यस्य आकाशस्य यत् कार्यं प्रति घटकार्यं प्रति पूर्ववृत्तित्वं गृह्यते, ननु तस्य आकाशस्य तत् कार्यं प्रति घटकार्यं प्रति अन्यथा सिद्धम्। आकाशस्य अत्र अन्यथा सिद्धत्वं निरूप्यते। यतः आकाशस्य यत् कार्यं प्रति घटकार्यं प्रति पूर्ववृत्तित्वं गृह्यते, तस्य आकाशस्य तत् कार्यं प्रति पूर्ववृत्तित्वं। यदा आकाशः वयं ननु शब्दाश्रयत्वेन तस्य कारणत्वे कान्यथा सिद्धिरिति चेत् पञ्चनीतिग्रहाणा इत्युक्ते आकाशत्वं शब्दकर द्वयोः स्तः। यदि शब्दस्य कारणम् इति वदामः तत्रापि आकाशत्वमेव वदामः, शब्दसमवायकारणत्वं। यदि घटस्य कारणम् आकाशः वदामः तत्रापि आकाशत्वम् इत्येव वदामः। किन्तु आकाशः इत्युक्ते किं भवति, आकाशत्वम् इत्युक्ते शब्दसमवायकारणत्वं। शब्दसमवायिकारणत्वस्य शब्दसमवायिकारणस्य शब्दसमवायिकारणत्वमेव अवच्छेदकं भवति। द्वयमपि द्वयोः स्थाने तत्र शब्दसमवायिकारणत्वम् इत्येव अर्थः लभ्यते, तदा भवति वा इत्युक्ते ननु शब्दाश्रयत्वेन एकस्मिन् प्रदेशे शब्दस्य आश्रयत्वं वदामः, न तु कारणत्वं। यदि कारणत्वमेव तत्र न स्यात्, आश्रयत्वं स्वीकुर्मः, तदा तृतीया अन्यथा सिद्धिः तत्र कथं भवेत्, कारणत्वेन खलु अन्यथा सिद्धिः तत्र सिद्ध्यते। इत्युक्ते ननु आकाशस्य शब्दं प्रति जनकत्वे किम् अवच्छेदकम् इति चेत् आकाशत्वम्। आकाशत्वं नाम शब्दसमवायिकारणत्वं, कार्यः तत्र शब्दः। आकाशनिष्ठायाः शब्दसमवायिकारणतायाः अवच्छेदकत्वं किम्, आकाशत्वम्।
पुनः शब्दसमवायकारणत्वमेव भवति। शब्दसमवायकान्तायाः अवच्छेदकः शब्दसमवायकारणत्वं न स्यात्। शब्दसमवायकारणतायाः अवच्छेदं किं भवति, पुनः शब्दसमवायकारणत्वं भवति, तत्तु न स्यात्। अतः किमुक्तं, कवत्वादिकं स्यात्। शब्दस्य कवत्वादिकम् इत्युक्ते तत्र कवत्वं स्वीकरणीयं वा, खवत्वं स्वीकरणीयं वा, गवत्वं स्वीकरणीयं वा, हवत्वं स्वीकरणीयं वा इत्यादिकं भवेत्। अतः यदि विनिगमनविरहात् विशेषपदार्थो वा, आकाशे यः विशेषपदार्थः वर्तते स एव तत्र अवच्छेदकं भवति इति उक्तम्। अन्यं प्रति पूर्वभावे ज्ञाते, अन्यं प्रति इत्युक्ते शब्दं प्रति पूर्वभावे ज्ञाते पूर्ववृत्तित्वं ज्ञातम् आकाशत्वं यत् पूर्वभावविज्ञानं तत् अन्यथा सिद्धम् इति उक्तं खलु। अन्यं प्रति पूर्वभावे ज्ञाते यत् पूर्वभावविज्ञानम्, अतः तृतीय अन्यथा सिद्धिः एवं वदति। चतुर्था अन्यथा सिद्धिः जनकं प्रति पूर्ववृत्तिम् अपरिज्ञाय न यस्य दृश्यते। जनकं प्रति चतुर्थम् अन्यथा सिद्धं नाम जनकं प्रति इति। यत् कार्यजनकं प्रति पूर्ववृत्तित्वं गृहीत्वा एव यस्य यत् कार्यं प्रति पूर्ववृत्तित्वं दृश्यते तस्य तत्कार्यं प्रति अन्यथा सिद्धति। यदा कुलालपितुः घटं प्रति इति लिखितमस्ति। यत् कार्यजनकं प्रति, यत् कार्यं घटकार्यं, घटकार्यजनक घटजनक कुलालं प्रति यस्य कुलालपितुः तस्य कुलालपितुः तत्कार्यं प्रति घटकार्यं प्रति अन्यथा सिद्धत्वम् इत्युक्तम्। अतः तस्य हि कुलालपितृत्वेन घटं प्रति जनकत्वेन अन्यथा सिद्धिः, कुलालत्वेन जनकत्वे तु इष्टापत्तिः, कुलालमात्रस्य घटं प्रति जनकत्वात्। कुलालस्य पितापि कुलालः एव खलु, सापि घटः जनयति एव खलु इत्युक्ते यदा कुलालपिता कुलालरूपेण घटं जनयति तदा सः कारणं भवति। यदा सः कुलालस्य पितृरूपेण तत्र तिष्ठति तदा तु अन्यथा सिद्धिः इति उदाहरणम् अस्ति। पञ्चमा अन्यथा सिद्धिः अतिरिक्तम् अथापि यत् भवेत्, अतिरिक्तम् अथापि स्यात् यद्भवेत् नेदावश्यक पूर्वभाविः। पञ्चम अन्यथा सिद्धं नाम अतिरिक्तम् एकम् आवश्यकतनेदपूर्ववर्तिनः एव कार्यसम्भवे तद्भिन्नम् अन्यथा सिद्धम्। एतत्तु दीपिकायामपि पठितमेव अस्ति। तत्र यदा कार्यम् अस्ति चेत् तत्र आवश्यकतनेदपूर्ववर्तिनः ये वर्तन्ते तेषामेव कारणार्थम् अन्येषां तु तत्र अन्यथा सिद्धत्वम् एवमेव अत्रापि। अत एव प्रत्यक्षे महत्त्वं कारणम् अत्र आवश्यकत्वम् इति किमर्थम् उक्तम् इति विवरणं दत्तमासीत्। अनेकद्रव्यत्वम् अन्यथा सिद्धं, तत्र महत्त्वम् आवश्यकत्वं तेन अनेकद्रव्यत्वम् अन्यथा सिद्धं, न च वैपरीत्ये किं विनिगमनम् इति वाच्यं महत्त्वप्रजातेः कारणतावच्छेदकत्वे लाघवात् इत्युक्तम्। यदि रूपं किमपि रूपं दृश्यते, किमपि दृश्यते चेत् महत्त्वात् दृश्यते, परमाणुः न दृश्यते, जडतः न दृश्यते, क्षणिकप्रकृतिरेव वयं द्रष्टुं शक्नुमः। तत्र उद्भूतरत्ने महत्त्वम् इति वयं वदामः। महत्त्वम् इत्युक्ते दृणके किं भवति, त्रयः दृणकाः सम्मिलिताः भवति खलु। तृणकात् चतुर्णकं किमपि महत्पर्यन्तम् आकाशपर्यन्तं किमपि तदा भवति चेत् प्रत्यक्षार्थं महत्त्वं तत्र विद्यते। किन्तु तत्र यत्र यत्र महत्त्वं विद्यते तत्र तत्र अनेकद्रव्यसमवेतत्वम् अस्ति। अनेकद्रव्यं समवेतं यत्र भवति तत्रैव द्रष्टुं शक्नुमः। एकद्रव्ये तु परमाणुः तु द्रष्टुं न शक्नुमः, जणिके तु द्रष्टुं न शक्नुमः। त्रिणकम् इत्युक्ते अनेकद्रव्यसमवेतत्वं तत्र वर्तते। यत्र यत्र अनेकसमवेतत्वं वर्तते तत्र तत्र द्रष्टुं शक्नुमः। यत्र यत्र महत्त्वं तत्र तत्र अनेकसमवेतत्वं वर्तते। अतः प्रत्यक्षार्थम् अस्माकं प्रत्यक्षे महत्त्वं कारणमेव, न अनेकद्रव्यसमवेतत्वं कारणम् इति संशये किं वदन्ति, तत्र लाघवरूपस्य लाघवम् इति एकम् अंशं तत्र दत्तं। लाघवं त्रिविधं भवति।
लाघवं शरीरकृतं भवति, सम्बन्धकृतं भवति, उपस्थितिकृतमपि भवति। अतः त्रिविधलाघव यत्र यत्र नैयायिकाः लाघवप्रियाः, यत्र यत्र लाघवं स्यात् तत्र तत्र लाघवमेव स्वीकरणीयं भवति। यदा यदि वयं वदामः महत्त्वम् इति वदामः, तस्य कारणतावच्छेदकं महत्त्वत्वम्। यदि अनेकद्रव्यसमवेतत्वं वदामः तस्य कारणतावच्छेदकम् अनेकद्रव्यसमवेतत्वम् इति। तत्र अनेकद्रव्यसमवेतत्वात् महत्त्वत्वं लाघवं खलु, अतः महत्त्वमेव तत्र कारणम्। अनेकद्रव्यसमवेतत्वम् अन्यथा सिद्धम् इति। तदैव यदि सम्बन्धं पश्यामः, सम्बन्धकृते लाघवं। यदि घटकार्ये पूर्वविदितं दण्डस्यापि अस्ति, दण्डत्वस्यापि अस्ति, द्वयोः वर्तते। दण्डस्य सम्बन्धः किं भवति? स्वजन्यभ्रमिजन्यभ्रमिमत्वं भवति। दण्डत्वस्य स्वाश्रयजन्यभ्रमिजन्यभ्रमिमत्वं। सम्बन्धे लाघवं कुत्र वर्तते? दण्डे वर्तते। यतः स्वजन्यभ्रमिजन्यभ्रमिमत्वं लाघवात् दण्डः एव कारणेन विद्यते। दण्डत्वम् अन्यथा सिद्धं। तदेव वयं उपस्थितिकृतभेदात्, उपस्थिति इत्युक्ते यत्र पाकजं भवति, पाकजस्तरे गन्धं प्रति पाकज क्रिया तु अस्माभिः दृष्टुं वर्तते। यदा यस्मिन् पदार्थे पूर्वे स्थित रूपरसगन्धादीनां परिवर्तनं भवति, तस्य नाशः पुनः नूतनस्य परिवर्तनं भवति, पाकजस्थलं भवति। तत्र रूपः अपि प्रागभावः भवति, गन्धः अपि प्रागभावः भवति। अतः वयं किं वदामः इत्युक्ते, वयं पाकजस्थले गन्धं प्रति रूपप्रागभावस्य किमर्थं न स्वीकरणीयम् इति। यदि गन्धं नूतनगन्धम् उत्पद्यते, उत्पद्यमानगन्धात् पूर्वं यदा गन्धाभावः रूपाभावः अपि वर्तते खलु, रूपाभावः किमर्थम् अत्र कारणं निश्चयम् इति वादः भवति। तत्र किं वदन्ति? उपस्थिति गौरवात्, उपस्थितिकृतभेदात्। अस्माकं प्रथमं पठितमेव आसीत्, द्वयोः परिवर्तनम् एकः समये एव भवति इति न वाच्यं। कदापि गन्धः अपि परिवर्तते, कदापि रूपः अपि परिवर्तते। तत्समये रूपप्रागभावः न स्यात्, रूपस्य प्रागभावः तत्र न वर्तते, तत्र स्वीकरणीयं न भवति। किन्तु अत्र किमुक्तं? रूपप्रागभावः किमर्थं न भवति इत्युक्ते, गन्धे गन्धप्रागभावः इति गन्धस्य उपस्थितिः तत्र अस्ति। अतः गन्धः तत्र कारणं भवति, गन्धप्रागभावः एव कारणं, रूपप्रागभावः अन्यथा सिद्धम् इति उक्तं। तदैव अत्र किञ्चित् अन्यदपि उक्तं। रासवेन यदि मृदा, रासवेन आनीत मृदा घटः जन्यते खलु, रासवस्यापि अत्र कारणता वर्तते खलु इत्युक्ते, वर्तते न वर्तते इति वक्तुं न शक्नुमः। यदि रासवेन यद्घटजनने रासवेन मृदा आनीता, तत्र रासवस्य कारणता वर्तते एव। किन्तु रासवेन यदि मृत् न आनीत, अन्यद्वाहनेन आनीत, अन्यद्व्यक्तिना आनीत, यदा कदापि येन केनापि आनीत, तत्रापि घटकार्यं तु अवश्यं भवत्येव। तत्र अवश्यकृतत्वं तस्य नास्ति, गार्धवस्य नास्ति, राशभस्य नास्ति। अतः राशभः अन्यथा सिद्धम् इत्युक्तं। किन्तु तत्र उक्तं खलु पञ्चमो राशभस्यात् इति तार्किकम् उक्तं खलु इत्युक्ते, चतुर्णामपि अन्यथा सिद्धानाम् अत्र अन्तर्भावः, तेषाम् आवश्यकता नास्ति। एका एव अन्यथा सिद्धिः, अतिरिक्तमदापि यद्भवेत् नियत आवश्यकपूर्ववर्तिनः इति आवश्यकृत नियतपूर्ववर्तिनः एव कार्यसम्भवे तद्भिन्नम् अन्यथा सिद्धम् इति लक्षणमेव पर्याप्तम् इत्युक्ते। सर्वे अपि तत्र उक्त सर्वे अन्येषां चतुर्णामपि अत्र एव अन्तर्भावः भवति इति वक्तुमेव योग्यते। यदि सर्वेषामपि अन्तर्भावः अत्र एव अत्र एका एव अन्यथा सिद्धिः सिद्ध्यति चेत् तेषां विवादः, तेषां कथनं किमर्थम् इति संशयः भवति खलु। तत्तु शिष्यबुद्धि वैसद्यार्थमेव। धन्यवादाः। यदि दोषाः सन्ति चेत् कृपया मां बोधयन्तु इति पुनः प्रार्थये।